ॐ त्रिपुरायै नमः ॐ षोडस्ये नमः ॐ मात्रे नमः ॐ त्र्यक्षराय नमः ॐ त्रितयायै नमः ॐ त्रये नमः ॐ सुन्दर्ये नमः ॐ सुमुख्यय नमः ॐ सेव्यायै नमः ॐ सामवेदपरायणाय नमः ॐ शारदाय नमः ॐ शब्दनिलयाय नमः ॐ सागरायै नमः ॐ सरिदम्बराय नमः ॐ शाय नमः शुद्धतनवे नमः ॐ साध्व्यै नमः ॐ शिवध्यानपरायणाय नमः ॐ स्वामिन्यै नमः ॐ शम्भुवनिताय नमः ॐ साम्भव्यै नमः ॐ सरस्वत्यै नमः ॐ समुद्रमतिन्यै नमः ॐ शीघ्रगामिन्यै नमः ॐ शीघ्रसिद्धिदायै नमः ॐ साधुसेव्यायै नमः ॐ साधुगम्यायै नमः ॐ साधुसन्तुष्टमानसायै नमः ॐ खट्वाङ्गधारिण्ये नमः ॐ खर्वायै नमः ॐ खड्गकर्परधारिण्ये नमः ॐ षड्वर्गभावरहितायै नमः ॐ षड्वर्गपरिचारिकायै नमः ॐ षड्वर्गायै नमः ॐ षडङ्गायै नमः ॐ ष नमः ॐ ष नमः ॐ क्रतुरूपायै नमः ॐ क्रतुमध्यै नमः ॐ ऋभुक्षक्रतुमण्डितायै नमः ॐ कवर्गादिपवर्गान्तायै नमः ॐ अन्धस्थाय नमः ॐ अन्तरूपिण्यै नमः ॐ अकारायै नमः ॐ अकाररहितायै नमः ॐ कालमृत्युजरापहाय नमः ॐ तन्यै नमः ॐ तत्वैश्वर्यै नमः ॐ तारायै नमः ॐ त्रिवर्षायै नमः ॐ ज्ञानरूपिण्यै नमः ॐ काल्यै नमः ॐ कराल्यै नमः ॐ कामेश्यै नमः ॐ क्षामायै नमः ॐ सं्याय नमः ॐ अरुन्धत्यै नमः ॐ निर्विकल्पायै नमः ॐ महावेगायै नमः ॐ महोत्साहाय नमः ॐ महोदैर्यै नमः ॐ महोदयायै नमः ॐ मेघायै नमः ॐ बलाकायै नमः ॐ विमलायै नमः ॐ विमलज्ञानदायिन्यै नमः ॐ गौर्यै नमः ॐ वसुन्धराय नमः ॐ गोप्रिय नमः ॐ गवां पत्नीसेवितायै नमः ॐ भगाङ्गाय नमः ॐ भगरूपायै नमः ॐ भक्तिभावपरायणायै नमः ॐ चिन्मस्तायै नमः ॐ महाधूमायै नमः ॐ धूम्रविभूषणाय नमः ॐ धर्मकर्मादिरहिताय नमः ॐ धर्मकर्मपरायणाय नमः ॐ सीतायै नमः ॐ मातङ्गिन्यै नमः ॐ मेधाय नमः ॐ मधुदैक्ष्यविनाशिन्यै नमः भैरव्यै नमः ॐ भुवनायै नमः ॐ मात्रे नमः ॐ अभयदायै नमः ॐ भवसुन्दर्यै नमः ॐ भावुकाय नमः ॐ भगलायै नमः ॐ कृत्यायै नमः ॐ बालायै नमः ॐ त्रिपुरसुन्दर्यै नमः ॐ रोहिण्यै नमः ॐ रेवत्यै नमः ॐ रम्यायै नमः ॐ रम्भायै नमः ॐ रावणवन्दितायै नमः ॐ शतयज्ञमयायै नमः ॐ सत्वाय नमः ॐ शतक्रतुवरप्रदाय नमः ॐ शतचन्द्राननाय नमः ॐ देव्यै नमः ॐ सहस्रादिच्यसन्निभायै नमः ॐ सोमसूर्याग्निनयनाय नमः ॐ व्याघ्रचर्माम्बरवृत्ताय नमः ॐ अर्धेन्दुधारिण्यै नमः ॐ मत्ताय नमः ॐ मदिराय नमः ॐ मदिरीक्षणाय नमः